शाश्वसङ्गलवत् पक्षस्तु सर्वत्र शोकाभावे नैयायिकपक्षे शोकः सम्भवति। तत्रापि उत्तरम् उच्यते, शत्रुमरणे कथं न शोचति, मित्रमरणे च शोचति, ततः कुत इति प्रष्टव्य। स्नेहादिति चेत् स्नेहे एव शोकहेतुरपकारी स त्यक्तव्य। ननु कदाचित् सुखं प्रयच्छति इति कथं त्यक्तुं शक्य इति चेत् तत्राह मोहजादिति। अज्ञानजातः स्नेहः कथं सुखं प्रयच्छेत्, नहि सन्निपात जातं सत्यं तापनोदनं करोति। तस्मात् मूर्छायां महद्दुःखं सुखमेव मन्यते, अन्यथा तन्निराकरणार्थं न यतेत। फलितमः तस्मात् इति। हे अङ्ग, वैकल्यम् इन्द्रियाणाम् अन्तःकरणं च विकलत्वं केवलं पदार्थज्ञानेन जातं तं विदित पदार्थ जहि नाशयित्यर्थः। अयम् एकांशेनापि स्थितः पुनः दुःखं दास्यमिति भावः। मध्ये राजा शङ्कते कथं त्वम् अनाथ इति रक्षकरहिता वने हि रक्षा अपेक्षते विषयाभावान् न कृपया। यस्य च आश्रयं कुतवन्त तद् नपुंसकम् अचेतनमिति उत्तरमः कालकर्म गुणादिनिति। किं तमेव रक्षक तत्र न तिष्ठति इति शोकः। अहोस्वित् रक्षकमात्रभावात् तत्र आद्यं निराकरोति। त्वं रक्षक इति पक्षस्तु अयुक्त। राजशब्दश्च देहवाचकत्वात् न एकेन ग्रहेण ग्रहान्तरं रक्षितुं शक्यते। किञ्च व्यवहारानुसारेणापि रक्षकत्वेन अन्यादेन कथं रक्षेत्? अयं देहः कालादीन कालप्रेरणा विना कथं रक्षेत्? कालस्तु निमित्तमिति अस्मिन् पक्षे अपि कर्मादीन। कालप्रेरणया यत् कर्म कृतवान् तत् फलभोगस्य आवश्यकत्वात् कर्मापि निमित्तम् एव च दष्टसापेक्षत्वा इति सामग्रीमपि सम्पादयति। तथापि पूर्वोक्त एव दोष। अन्य यथा अन्यन्येव स्वभावभूता ते गुणाः, अतः त्रिदोष व्याप्त स्वयं च पञ्चभूतविकार भूतानि तु भक्षकानि, यैः आत्मैव भक्षिता तथा सर्पग्रस्त इति। अजगर गलित परं बहिः स्थितम्, अतः त्वां धृतराष्ट्र शोचेन वहति, न तु त्वं धृतराष्ट्र इत्यर्थः। भक्षभावस्तु न शङ्कनीय। सर्वथैव भगवता भक्षं क्लुप्तमिति वदन् कोऽपि रक्षको नास्ति इति पक्षं दूषयति। अहस्तानीति आदौ अवस्रष्टव्यत्वेन जीवा एव उपस्थिता, तेषां सृष्टीनां देहनिर्माणेन तत्र प्रवेशनं। तत उत्तरत्र वृक्षाद्यार्थम् अन्नसर्गे कर्तव्ये जीवातिरिक्तं च अलभ्यमान सर्वमेव अन्नमतरं च कृतवान्। तथा सामान्य प्रकारो विशेषश्च सामान्य लौकिकं विशेषो वैदिक, तथा सामान्य प्रकारेण विवर्तमः अतस्तानि सहस्तानामिति च उपलक्षणमेतत्। बलवतां दुर्बलं भक्ष्यं तद्बलं क्रियेति हस्तपादौ क्रियायां करणे इति तयोर्ग्रहणम्। सहस्रा अपि अहस्तानां भक्ष्या भवन्ति, अतः मनुष्य अजगरादीनं महान्तो अपि फाल्गुणं भक्ष्य। अतो बलाभिप्रायेण एतद् उक्तं, प्रायेण अभिप्रायेण वा अहस्तानि मत्स्यादीनि पहत्यानि तृणादीनि जीवाधिष्ठानं नास्ति तदेव नास्ति, भावे वा घटादेरेव न भक्षता। अत एव भगवता सर्वत्र भक्षं क्लप्तमिति न चिन्ता कार्य। निवारफलादेव अपि अन्ये सत्वात्। ननु कथम् एवं भगवान् करोति? स्वसृष्टि अन्यं खादयति तत्र तदिदं भगवान् इति। वैषम्यनिर्गुणेन भगवतो नस्तः स्व आत्मानमेव करोति इति, तदा इदं जगद् भगवान् तत हेतु तदिति। यस्मात् कारणात् सर्वस्वं भक्ष्यं तस्मात् न अन्यो भक्षयितुं शक्नोति। राजानीति सम्बोधनं न्यायेन दण्डार्थं, तेन यदि अन्यमन्यो भक्षयेत् राजदण्डादि स्यात्। ननु भगवतो अपि अनुचितं यः स्वयं कृत्वा स्वयं भक्षयति इति तथा एक इति। सृज्यश्च अष्टौ अभेदात् सृष्टानामपि च। ननु एतदपि अयुक्तम्। आत्मानं भक्षयति इति तत्र आत्मेति। सतति व्याप्नोति आत्मा सर्वमेव व्याप्नोति इति बहिस्थितम् अन्तर्प्रविशति, स्वस्मिन् एव च स्वयम् अन्तर्बहिर्भवति इति वस्तुवृतम्। तत्र भक्षादिव्यवहारस्तु नहि सृष्टिश्च अभक्षणे आत्मनैव अवतिष्ठति। ननु अन्यजीवाधीष्टं कथं भक्षयति? तत्र आत्मनाम् आत्मेति भक्षकानामपि उपसंहारार्थे इति अर्थः। अथवा जडानाम् उपसंहारे अपि जीवानां विद्यमानत्वात् कथम् एकम् इति तथा आत्मनम् आत्मेति स्वरूपम् इति अर्थः। ननु तथापि जीवदया न भक्षेदिति तत्र स्वदगिति स्वस्मिन्नेव दृष्टिः यस्य अन्यापि अन्य आत्मत्वेनैव च जानाति स्वभोगार्थं वा अन्यान् न पश्यति। ननु स का अस्ति इति आशङ्कया अन्तरो अन्तरो भाति इति अन्तरम् अन्तराच्च बाह्याभ्यन्तर भावेन स एव भाति इत्यर्थः। स सर्वत्र भक्षकत्वेन उपस्थितः इति उपदेशं वेदप्रकारेण फलपरवशितं मन्यमानाम् आह पश्यन्तमिति तमे सर्वं सर्वत्र भासमानं न पक्ष्यम इत्यर्थः। ननु एकस्य कथम् अनेक प्रकारकत्वं तथा मायो अवरुदेति माया प्रतिरूपत्वेन उक्तत्वान् ततः सबन्धो जलचन्द्रवत् अग्निवत् अनेकदा भाति इत्यर्थः। एवं रक्षकत्वभावम् आशङ्क्य।